श्योना पृथिवीनो भवानक्षरा निवेशनी जछानः सर्वसप्रथाः पूर्वोष्वं भूमि कुर्मनन्त देवताभ्यो नमः सकलोपचारार्थे गन्धाक्षपुष्पाणि समर्पयामि पृथ्वी परि उपवेशनम् पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वञ्चदानय मां देवीं पवित्रं कुरु चाशनमं भूम्यै नमः कुर्माय नमः शेषाय नमो नमन्ताय नमः धर्षताय नमः नमस्कारः नमस्करोमि स्वस्ति नितितिरकरणम् ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ददातु रेखदशुभा मरुतः वृष्टिर्मातरः शुभञ्जावानो विदधे कुजग्मयः अग्निजिह्वा मनवः सूरचक्षुषो विश्वेनो देवा अवशागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येर्माक्षभिर्जत्राः स्थिरे रङ्गे दुष्टुवाग्मस्तनो भूयसे मयि देवैतञ्जदायुः शतमिन्नु शरदो अन्तदेवारित्राणशक्राजरशन्तनुर्नम पुत्राशौ पितरो भवन्ति मानोत्यारीरिखदायुगन्तोः सुशान्तिरभवतोऽथ देवी देवतानां नमस्कारः ओम श्रीमन्महागणाधिपतये नमः ओम इष्टदेवताभ्यो नमः ओम कुलदेवताभ्यो नमः ओम ग्रामदेवताभ्यो नमः ओम स्थानदेवताभ्यो नमः ओम वास्तुदेवताभ्यो नमः ओम वाणिरण्यगर्भाभ्यो नमः ओम शतिपुरन्दराभ्यो नमः ओम लक्ष्मी नारायणाभ्यो नमः ओम उमा महेश्वराभ्यो नमः ओम मातृ पितृ गुरु चरण कमल पंकजेभ्यो नमः ओम सर्वेभ्यो देवेभ्यो नमः ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः एतद् कर्मप्रदान देवी भगवती सूर्य नारायण सहित भगवती श्रीरन्नादेव्यै नमः महागणपतये नमः भगवान सत्यनारायणाय नमो नमः एवान् सर्वान् देवान् नमस्कृत्य पुण्यं पुण्याहं दीर्घमायुरस्तुति भवन्तु ब्रुवन्तु अस्तु पुण्यं पुण्याहं दीर्घमायुः विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरान् सरस्वती प्रणम्यादौ सर्वकार्यार्थसिद्धये अस्ते साक्षात् कुसुमोपेतो जलमादाय